रामायणं बालकाण्डं नवमः सर्गः। एतत् श्रुत्वा रहः सूतो राजा नमीदमब्रवीत् सूयतां तत् पुरावृत्तं पुराणे च मया श्रुतं ऋत्विग्भिरपदिष्टोऽयं पुरावृत्तो मया श्रुतः सनत्कुमारो भगवान् पूर्वं कथितवान् कथां ऋषीणां सनिधौ राजस्तव पुत्रागमं प्रति काश्यपस्य च पुत्रोऽस्ति बिभाण्डक इति श्रुतः ऋष्यशृङ्ग इति ख्यातः तस्य पुत्रो भविष्यति स वने नित्यसमृद्धो मुनिर्वनचरः सदा नाम्ना जानाति विप्रेन्दो नित्यं पित्रानुवर्तनात् दैविध्यं ब्रह्मचर्यस्य भविष्यति महात्मनः लोकेषु प्रथितं राजन् विप्रेश्च कथितं सदा तस्यैवं वर्तमानस्य कालः समभिवर्तत अग्निं शुश्रूषमाणस्य पितरं च यशस्विनीम् एतस्मिन्नेव काले तु रोमपादः प्रतापवान् अग्ने सुप्रथितो राजा भविष्यति महाबलः तस्य व्यतिक्रमादराज्ञो भविष्यति सुदारुणा अनावृष्टिः सुघोरा वै सर्वलोकभयावह अनावृष्ट्यां तु वृत्यायां राजा दुःखसमन्वितः ब्राह्मणाच्छ्रुतसमृद्धान् सामानीय प्रवक्ष्यति भवन्तः श्रुतकर्माणो लोकचारित्रवेदिनः समादिशन्तु नियमं प्रायश्चित्तं यथा भवेत् इत्युक्तास्ते ततो राज्ञा सर्वे ब्राह्मणसत्तमः व्यक्षन्ति ते महीपालं ब्राह्मणा वेदपारगः बिभाण्डकसुतं राजन् सर्वोपायैरिहानय आनाय तु महीपाल ऋष्यशृङ्गं सुसत्कृतं बिभाण्डकसुतं राजन् ब्राह्मणं वेदपारगं प्रयच्छ कन्यां शान्तां वै विधिना सुसमाहितः तेषां तु वचनं श्रुत्वा राजा चिन्तां प्रपत्स्यते केनोपायेन वै शक्य मिहानेतुं स वीर्यवान् ततो राजा विनिश्चित्य सह मन्त्रेभिरात्मवान् पुरोहितममात्यांश्च प्रेषयिष्यति सत्कृतान् ते तु राज्ञो वचः श्रुत्वा व्यथिता विनताननः न गच्छेम ऋषिर्भीता अनुनेष्यन्ति तं नृपं व्यक्षन्ति चिन्तयित्वा ते तस्योपायांश्च तान् क्षमान् आनेष्यामो वयं विप्रं न च दोषो भविष्यति एष भङ्गाधिपेनैव गणिकाभिर्ऋषेः सुतः आनीतो वर्षयद्देवः शान्ता चास्मै प्रदीयते ऋष्यशृङ्गस्तु जामाता पुत्रांस्तव विधास्यति सनत्कुमार कथिता मे तावद्व्याहतं मया अथ हृष्टो दशरथः सुमन्त्र प्रत्यभासत यथर्ष्य शृङ्गोस्थानीतो येनोपायेन शोच्यताम् इत्यर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे नवमः सर्गः।